जय जय श्री सुदर्शन। ಇದು ಶ್ರೀ ದೇವನಾಯಕ ಪಂಚಾಶತ್ ಸ್ಟೆಪ್ 1. ಶ್ರೀಮಾನ್ ವೆಂಕಟನಾಥಾರ್ಯ ಕವಿತಾರ್ಕಿಕ ಕೇಸರಿ ವೇದಾಂತಾಚಾರ್ಯವರ್ಯೋ ಮೇ ಸನ್ನಿಧತ್ತಾಂ ಸದಾ ಹೃದಿ ಪ್ರಣತ ಸುರ ಕಿರೀಟ ಪ್ರಾಂತ ಪ್ರಣತ ಸುರ ಕಿರೀಟ ಪ್ರಾಂತ ಪ್ರಣತ ಸುರ ಕಿರೀಟ ಪ್ರಾಂತ ಮಂದಾರಮಾಲಾ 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 ವಿಗಲಿತ ಮಕರಂದ ವಿಗಲಿತ ಮಕರಂದ ವಿಗಲಿತ ಮಕರಂದ ಸ್ನಿಗ್ಧ ಪಾದಾರವಿಂದಃ ಸ್ನಿಗ್ಧ ಪಾದಾರವಿಂದಃ ಸ್ನಿಗ್ಧ ಪಾದಾರವಿಂದಃ ಪಶುಪತಿ ವಿಧಿ ಪೂಜ್ಯಃ ಪಶುಪತಿ ವಿಧಿ ಪೂಜ್ಯಃ ಪಶುಪತಿ ವಿಧಿ ಪೂಜ್ಯಃ ಪದ್ಮಪತ್ರಾಯತಾಕ್ಷಃ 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 ಫಣಿಪತಿಪುರನಾಥಃ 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 ಪಾತು ಮಾಂ ದೇವನಾಥಃ ಪಾತು ಮಾಂ ದೇವನಾಥಃ ಪಾತು ಮಾಂ ದೇವನಾಥಃ ದೇವಾಧಿನಾಥ ಕಮಲ ದೇವಾಧಿನಾಥ ಕಮಲ ದೇವಾಧಿನಾಥ ಕಮಲ ಪೃತನೇಶ ಪೂರ್ವಾಂ ಪೃತನೇಶ ಪೂರ್ವಾಂ ಪೃತನೇಶ ಪೂರ್ವಾಂ ದೀಪ್ತಾಂತರಾಂ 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 ವಕುಲಭೂಷಣನಾಥ ಮುಖ್ಯೈಃ ವಕುಲಭೂಷಣನಾಥ ಮುಖ್ಯೈಃ ವಕುಲಭೂಷಣನಾಥ ಮುಖ್ಯೈಃ ರಾಮಾನುಜ ಪ್ರಭೃತಿಭಿಃ ರಾಮಾನುಜ ಪ್ರಭೃತಿಭಿಃ ರಾಮಾನುಜ ಪ್ರಭೃತಿಭಿಃ ಪರಿಭೂಷಿತಾಗ್ರಾಂ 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 ಗೋಪ್ತ್ರೀಂ ಜಗಂತಿ ಗೋಪ್ತ್ರೀಂ ಜಗಂತಿ ಗೋಪ್ತ್ರೀಂ ಜಗಂತಿ ಗುರುಪಂಕ್ತಿಂ ಅಹಂ ಪ್ರಪದ್ಯೆ ಗುರುಪಂಕ್ತಿಂ ಅಹಂ ಪ್ರಪದ್ಯೆ ಗುರುಪಂಕ್ತಿಂ ಅಹಂ ಪ್ರಪದ್ಯೆ ದಿವ್ಯೇ ದಯಾಜಲನಿಧೌ ದಿವ್ಯೇ ದಯಾಜಲನಿಧೌ ದಿವ್ಯೇ ದಯಾಜಲನಿಧೌ ದಿವಿಷಣ್ಣಿಯಂತುಃ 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 ತೀರ್ಥಂ ನಿದರ್ಶಿತವತಃ ತೀರ್ಥಂ ನಿದರ್ಶಿತವತಃ ತೀರ್ಥಂ ನಿದರ್ಶಿತವತಃ ತ್ರಿಜಗನ್ನಿಷೇವ್ಯಂ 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 ಪ್ರಾಚಃ ಕವೀನ್ ಪ್ರಾಚಃ ಕವೀನ್ ಪ್ರಾಚಃ ಕವೀನ್ ನಿಗಮ ಸಂಹಿತ ಸೂನೃತೋಕ್ತೀನ್ ನಿಗಮ ಸಂಹಿತ ಸೂನೃತೋಕ್ತೀನ್ ನಿಗಮ ಸಂಹಿತ ಸೂನೃತೋಕ್ತೀನ್ ಪ್ರಾಚೇತಸ ಪ್ರಭೃತಿಕಾನ್ ಪ್ರಾಚೇತಸ ಪ್ರಭೃತಿಕಾನ್ ಪ್ರಾಚೇತಸ ಪ್ರಭೃತಿಕಾನ್ ಪ್ರಣಮಾಮ್ಯಭೀಕ್ಷ್ಣಂ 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 ಮಾತಸ್ತ್ವಮಂಬುರುಹವಾಸಿನಿ ಮಾತಸ್ತ್ವಮಂಬುರುಹವಾಸಿನಿ ಮಾತಸ್ತ್ವಮಂಬುರುಹವಾಸಿನಿ
किञ्चिदेतत् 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 विज्ञाप्यते मयि कुरुष्व विज्ञाप्यते मयि कुरुष्व विज्ञाप्यते मयि कुरुष्व तथा प्रसादम् तथा प्रसादम् तथा प्रसादम् आकर्णयिष्यति यथा आकर्णयिष्यति यथा आकर्णयिष्यति यथा विबुधेश्वरस्ते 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 प्रेयानसौ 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 पृथुकजल्पितवन्मदुक्तिम् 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 निर्विश्यमानविभवम् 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 निगमोत्तमाङ्गैः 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 स्तोतुम् क्षमम् मम च स्तोतुम् क्षमम् मम च स्तोतुम् क्षमम् मम च देवपते भवन्तम् देवपते भवन्तम् देवपते भवन्तम् गावः पिबन्तु गणशः गावः पिबन्तु गणशः गावः पिबन्तु गणशः कलशाम्बुराशिम् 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 किं तेन तर्णकगणाः किं तेन तर्णकगणाः किं तेन तर्णकगणाः तृणमाददानाः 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 अज्ञातसीमकम् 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 अनन्तगरुत्मदाद्यैः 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 तं त्वां समाधिनियतैः तं त्वां समाधिनियतैः तं त्वां समाधिनियतैः अपि सामि दृष्टम् अपि सामि दृष्टम् अपि सामि दृष्टम् तुष्टुषतो मम तुष्टुषतो मम तुष्टुषतो मम मनोरथसिद्धिदायी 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 दासेषु सत्य इति दासेषु सत्य इति दासेषु सत्य इति धारय नामधेयम् धारय नामधेयम् धारय नामधेयम् विश्राणयन्मम विशेष विश्राणयन्मम विशेष विश्राणयन्मम विशेष विदामनिन्द्याम् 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 अन्तर्वतीम् गिरम् अन्तर्वतीम् गिरम् अन्तर्वतीम् गिरम् अहीन्द्रपुराधिराज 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 स्तव्यस्तव प्रिय इतीव स्तव्यस्तव प्रिय इतीव स्तव्यस्तव प्रिय इतीव तपोधनोक्तम् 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 स्तोतेति च
स्तोतेति च त्वदभिधानम् अवन्ध्ययत्वम् संरक्षणीयम् अमराधिपते त्वयैव दूरं प्रयातमपि दुस्त्यज गाढबन्धम् आकृष्टवान् अनुभवान् अनुकम्पमानः सूत्रानुबद्धशकुनी क्रमतः स्वयं माम् व्यामोहिता विविधभोगमरीचिकाभिः विश्रान्तिमद्य लभते विबुधैकनाथ गम्भीरपूर्णमधुरम् मम धीर्भवन्तम् ग्रीष्मे तटाकमिव शीतमनुप्रविष्टा दिव्ये पदे जलनिधौ निगमोत्तमाङ्गे स्वान्ते सताम् सवितृमण्डलमध्यभागे ब्रह्माचले च बहुमानपदे मुनीनाम् व्यक्तिं तव त्रिदशनाथ वदन्ति नित्याम् तीर्थैर्वृतम् वृजिनदुर्गतिनाशनार्हैः शेषक्षमा विहगराज
विरिञ्च जुष्टैः विरिञ्च जुष्टैः विरिञ्च जुष्टैः नाथ त्वया नतजनस्य नाथ त्वया नतजनस्य नाथ त्वया नतजनस्य भवौषधेन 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 प्रख्यातम् औषधगिरिम् प्रख्यातम् औषधगिरिम् प्रख्यातम् औषधगिरिम् प्रणमन्ति देवाः प्रणमन्ति देवाः प्रणमन्ति देवाः स्वाधीन विश्वविभवम् स्वाधीन विश्वविभवम् स्वाधीन विश्वविभवम् भगवन् विशेषात् भगवन् विशेषात् भगवन् विशेषात् त्वाम् देवनायकमुशन्ति त्वाम् देवनायकमुशन्ति त्वाम् देवनायकमुशन्ति परावरज्ञाः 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 प्रायः प्रदर्शयितुम् प्रायः प्रदर्शयितुम् प्रायः प्रदर्शयितुम् एतदिति प्रतीमः एतदिति प्रतीमः एतदिति प्रतीमः त्वद्भक्तिभूषितधियाम् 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 इह देवभावम् इह देवभावम् इह देवभावम् तत्त्वानि यानि तत्त्वानि यानि तत्त्वानि यानि चिदचित् प्रविभागवन्ति चिदचित् प्रविभागवन्ति चिदचित् प्रविभागवन्ति त्रय्यन्तवृद्धगणितानि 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 सितासितानि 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 दीव्यन्ति तानि दीव्यन्ति तानि दीव्यन्ति तानि अहि पुरन्दरधामनाथ अहि पुरन्दरधामनाथ अहि पुरन्दरधामनाथ दिव्यास्त्रभूषणतया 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 तव विग्रहेऽस्मिन् तव विग्रहेऽस्मिन् तव विग्रहेऽस्मिन् भूषायुधैरधिगतम् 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 निजकान्तिहेतोः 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 भुक्तम् प्रियाभिः भुक्तम् प्रियाभिः भुक्तम् प्रियाभिः अनिमेषविलोचनाभिः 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 प्रत्यङ्गपूर्णसुषमासुभगम् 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 वपुस्ते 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 दृष्ट्वा दृशौ विबुधनाथ दृष्ट्वा दृशौ विबुधनाथ दृष्ट्वा दृशौ विबुधनाथ न तृप्यतो मे न तृप्यतो मे न तृप्यतो मे वेदेषु निर्जरपते
वेदेषु निर्जरपते वेदेषु निर्जरपते निखिलेष्वधीतम् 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 व्यासादिभिर्बहुमतम् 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 तव सूक्तमग्र्यम् तव सूक्तमग्र्यम् तव सूक्तमग्र्यम् अङ्गान्यमूनि भवतः अङ्गान्यमूनि भवतः अङ्गान्यमूनि भवतः सुभगान्यधीते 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 विश्वं विभो जनितवन्ति विश्वं विभो जनितवन्ति विश्वं विभो जनितवन्ति विरिञ्च पूर्वम् विरिञ्च पूर्वम् विरिञ्च पूर्वम् देवेश्वरत्वमिह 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 दर्शयितुं क्षमस्ते दर्शयितुं क्षमस्ते दर्शयितुं क्षमस्ते नाथ त्वयापि शिरसा नाथ त्वयापि शिरसा नाथ त्वयापि शिरसा विधृतः किरीटः विधृतः किरीटः विधृतः किरीटः एकीकृतद्युमणिबिम्ब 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 सहस्रदीप्तिः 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 निर्मूलयन्मनसि मे निर्मूलयन्मनसि मे निर्मूलयन्मनसि मे निबिडं तमिश्रम् निबिडं तमिश्रम् निबिडं तमिश्रम् मुग्धस्मितामृतशुभेन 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 मुखेन्दुना ते मुखेन्दुना ते मुखेन्दुना ते संगम्य संसरन संगम्य संसरन संगम्य संसरन संज्वर शान्तये नः संज्वर शान्तये नः संज्वर शान्तये नः सम्पद्यते विबुधनाथ सम्पद्यते विबुधनाथ सम्पद्यते विबुधनाथ समाधियोग्या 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 शर्वर्यसौ कुटिलकुन्तल शर्वर्यसौ कुटिलकुन्तल शर्वर्यसौ कुटिलकुन्तल कान्तिरूपा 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 बिम्बाधरम् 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 विकचपङ्कजलोचनं ते विकचपङ्कजलोचनं ते विकचपङ्कजलोचनं ते लम्बालकम् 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 ललितकुण्डलदर्शनीयम् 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 कान्तं मुखम् कान्तं मुखम् कान्तं मुखम् कनककैतककर्णपूरम् कनककैतककर्णपूरम् कनककैतककर्णपूरम्
स्वान्तं विभूषयति स्वान्तं विभूषयति स्वान्तं विभूषयति देवपते मदीयम् देवपते मदीयम् देवपते मदीयम् लब्धातिथौ क्वचिदियम् लब्धातिथौ क्वचिदियम् लब्धातिथौ क्वचिदियम् रजनीकरेण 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 लक्ष्मी स्थिरासुरपते लक्ष्मी स्थिरासुरपते लक्ष्मी स्थिरासुरपते भवतो ललाटे भवतो ललाटे भवतो ललाटे यत्स्वेदबिन्दुकणिकोद्गत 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 बुद्बुदान्तः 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 त्रक्ष्यः पुरास पुरुषो जनी त्रक्ष्यः पुरास पुरुषो जनी त्रक्ष्यः पुरास पुरुषो जनी शूलपाणिः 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 लावण्यवर्षिणी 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 ललाटतटे घनाभे ललाटतटे घनाभे ललाटतटे घनाभे बिभ्रत्तटिद्गुणविशेषमिव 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 ऊर्ध्वपुण्ड्रम् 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 विश्वस्य निर्जरपते विश्वस्य निर्जरपते विश्वस्य निर्जरपते तमसावृतस्य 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 मन्ये विभावयसि मन्ये विभावयसि मन्ये विभावयसि माङ्गलिकप्रदीपम् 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 आहुश्रुतिम् विबुधनायक आहुश्रुतिम् विबुधनायक आहुश्रुतिम् विबुधनायक तावकीनाम् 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 आशागणप्रसवहेतुम् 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 अधीतवेदाः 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 आकर्णिते तदीयमार्तरवे आकर्णिते तदीयमार्तरवे आकर्णिते तदीयमार्तरवे प्रजानाम् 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 आशाः प्रसादयितुम् आशाः प्रसादयितुम् आशाः प्रसादयितुम् आदिशति स्वयं त्वाम् आदिशति स्वयं त्वाम् आदिशति स्वयं त्वाम् कन्दर्पलाञ्छनतनुः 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 त्रिदशैकनाथ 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 कान्तिप्रवाहरुचिरे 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 तव कर्णपाशे तव कर्णपाशे तव कर्णपाशे पुष्यत्यसौ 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 प्रतिमुखस्थितिदर्शनीया
प्रतिमुखस्थितिदर्शनीया प्रतिमुखस्थितिदर्शनीया भूषामयी मकरिका भूषामयी मकरिका भूषामयी मकरिका विविधान् विहारान् विविधान् विहारान् विविधान् विहारान् नेतुं सरोजवसतिः नेतुं सरोजवसतिः नेतुं सरोजवसतिः निजमाधिराज्यम् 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 नित्यं निशामयति नित्यं निशामयति नित्यं निशामयति देवपते भ्रुवौ ते देवपते भ्रुवौ ते देवपते भ्रुवौ ते एवं न चेदखिलजन्तु एवं न चेदखिलजन्तु एवं न चेदखिलजन्तु विमोहनार्हा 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 किं मातृका भवति किं मातृका भवति किं मातृका भवति कामशरासनस्य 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 आलक्ष्य सत्वम् आलक्ष्य सत्वम् आलक्ष्य सत्वम् अतिवेलदयोत्तरङ्गम् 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 अभ्यर्थिनाम् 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 अभिमतप्रतिपादनार्हम् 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 स्निग्धायतम् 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 प्रथिमशालि सुपर्वनाथ प्रथिमशालि सुपर्वनाथ प्रथिमशालि सुपर्वनाथ दुग्धाम्बुधेरनुकरोति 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 विलोचनं ते विलोचनं ते विलोचनं ते विश्वाभिरक्षण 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 विहारकृतक्षणैस्ते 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 वैमानिकाधिप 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 विडम्बितमुग्धपद्मैः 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 आमोदवाहिभिः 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 अनामयवाक्यगर्भैः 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 आर्द्रीभवामि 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 अमृतवर्षनिभैरपाङ्गैः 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 नित्योदितैर्निगम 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 निःश्वसितैस्तवैषा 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 नासानभश्चरपते
नासानभश्चरपते नासानभश्चरपते नयनाब्धिसेतुः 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 आम्रेडितप्रियतमा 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 मुखपद्मगन्धैः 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 आश्वासिनी भवति आश्वासिनी भवति आश्वासिनी भवति सम्प्रति मुह्यतो मे सम्प्रति मुह्यतो मे सम्प्रति मुह्यतो मे कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। वादित्विपशिरोभङ्गपञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्यः शिरं विजयतां भुवि। श्रीमते निगमान्तमहादेशिकाय नमः।